श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुचरणकमलेभ्यो नमः। अथ गणेशगीता चतुर्थोऽध्यायः। वैद्यसन्न्यासयोगः। वरेण्य उवाच सन्न्यस्ति चैव योगश्च कर्मणां वर्ण्यते त्वया उभयोर्निश्चितं त्वेकं श्रेयो यद्वद मे प्रभो। श्रीगजानन उवाच क्रियायोगो वियोगश्च उभौ मोक्षस्य साधने तयोर्मध्ये क्रियायोगत्यागास्तस्य विशिष्यते। द्वन्द्वदुःखसहो द्वेष्टा यो न काङ्क्षति चित्किञ्चन मुच्यते बन्धनात् सद्यो नित्यं सन्न्यासवान् सुखम्। वदन्ति भिन्नफलको कर्मणस्त्यागसङ्ग्रहौ मूढाल्पज्ञास्तयो एकं संयुजीत विचक्षण। यदेव प्राप्यते त्यागात् तदेव योगतः फलम्। संग्रहं कर्मणो योगं यो विन्दन्ति स विन्दति। केवलं कर्मणां न्यासं सन्न्यासं न विदुर्बुधः कुर्वन् इच्छया कर्म योगी ब्रह्मैव जायते। निर्मलो यतचित्तात्मा जितखो योगतत्परः आत्मनं सर्वभूतस्थं पश्यन् कुर्वन्न लिप्यते। तत्त्वविद्या योगयुक्तात्मा करोमीति न मन्यते। एकादशीन् इन्द्रियाणि कुर्वन्ति कर्मसङ्ख्ययः तत्सर्व अर्पयेद् ब्रह्मण्यपि कर्म करोति यः। न लिप्यते पुण्यपापैर्भानुजलगतो यथा कायिकं वाचिकं बौद्ध ऐन्द्रियं मानसं तथा। त्यक्ता वासां कर्म कुर्वन्ति योगज्ञाश्चित्तशुद्धये। योगहीनो नरः कर्म फलहाया करोत्यलम्। बध्यते कर्म बीजैः सह ततो दुःखं समुष्णुते। मनसा सकलं कर्म त्यक्त्वा योगी सुखं वसेत्। न कुर्वन् कारयान् वापि नन्दस्वभ्रेष्वपत्तने। न क्रिया न च कर्तृत्वं कस्यचित् सृज्यते मया। न क्रिया बीजसम्पर्कः शक्त्या तत् क्रियते किलम्। कस्यचित् पुण्यपापानि न स्पृशामि विभुर्नृप। ज्ञानमूढा विमोह्यन्ते मोहेनावृतबुद्धयः। विवेकेनात्मनो ज्ञानं येषां नाशितात्मना तेषां विकासमायाति ज्ञानादित्यवत् परम्। मन्निष्ठा मद्धियोऽत्यन्तं मच्चित्ता मयि तत्परा अपुनर्भवमायान्ति विज्ञानाशितस्तैनसः। ज्ञानविज्ञानसंयुक्ते द्विजेग विगजादिषु समीक्षणा महात्मानः पण्डिता स्वपचे सुनि। वश्य स्वर्गो जगतेषां जीवन्मुक्ता समीक्षणा। यतो दोषं ब्रह्म समं तस्मात् तैर्विषयीकृतम्। प्रिया प्रिये प्राप्य हर्षादेशो ये प्राप्नुवन्ति न। ब्रह्मश्रेता सम्मोना ब्रह्मज्ञा समबुद्धयः। वरेण्य उवाच किं सुखं त्रिषु लोकेषु देवा गन्धर्वयोनिषु। भगवान् कृपया तन्मे वद विद्याविशारद। श्रीगजानन उवाच आनन्द अश्नुते शक्ता स्वात्मारामो निजात्मनि। अविनाशी सुखं तद्विन सुखं विषयादिषु। विषयोत्थानि सौख्यानि दुःखानां तानि हेतव। उत्पत्तिनाशयुक्तानि तत्रासक्तो न तत्त्ववित्। कारणे सति कामस्य क्रोधस्य सहति च यः।
तौ जेतो भस्मवीराहात सशोकं चिरमश्नुते अन्तरनिष्ठोऽन्तप्रकाशो अन्तशोको अन्तरातिर्लभेत असन्दिग्धोऽक्षयं ब्रह्म सर्वभूतहितार्थकृत जेतारा षड्रिपूणां ये शमीनो दमिनस्तथा तेषां समन्ततो ब्रह्म स्वात्मा ज्ञानां विभात्यहो आसनेषु समासीन त्यक्तवेमान् विषयान् बहिः संस्तभ्य भ्रुकुटिमास्ते प्राणायामपरायणः प्राणायामं तु संरोधं प्राणापानसमुद्भवम् वदन्ति मुनयस्तं च त्रिधा भूतं वितस्थितः प्रमाणं भेदतो विद्धि लघु मध्यममुत्तमम् दशभिर्व्याधिकैर्वर्णैः प्राणायामो लघु स्मृतः चतुर्विंशत्यक्षरो यो मध्यमास उदाहृतः षट्त्रिंशल्लघुवर्णो यः उत्तमसोऽभिधीयते सिंहं शार्दूलकं वापि मत्तवेत्तं मृदुतां यथा नयन्ति प्राणिनास्तद्वत् प्राणापानो सुसादयेत् पीडयन्ति मृगास्तेन लोकान् वश्यं गता नृप दहति न तथा वायुः संतब्धो न च तत्तनुम् यथा यथा नरः कश्चित् सोपानावलिमाक्रमेत तथा तथा वशीकुर्यात् प्राणापानौ हि योगवित् पूरकं कुम्भकं चैव रेचकं च ततोऽभ्यसेत् अतीतानागता ज्ञानी तथा स्यात् जगति तले प्राणायाम द्वादशैर्भिरुत्तमैर्धारणा मता योगस्तु धारणे द्वेषाद् योगी सस्ते सदाभ्यसेत एवं यः कुरुते राजन् स्त्रीकालज्ञ सजायते अनायासेन तस्य स्यादवश्यं लोकत्रयं नृप ब्रह्मरूपं जगत् सर्वं पश्यति स्वान्तरात्मनि एवं योगश्च सन्न्यास समान फलदायिनो जन्तूनां हितकर्तारं कर्मणां फलदायिनं मां ज्ञात्वा मुक्तिमाप्नोति त्रैलोक्यास्येश्वरं विभुम्। जय जय श्रीमद्गणेश गीता सुपनिषत्सु अर्थगर्भासु योगामृतार्थशास्त्रे श्रीगणेशपुराणे उत्तरखण्डे गजाननवरेण्य संवादे वैद्यसन्न्यासयोगो नाम चतुर्थोऽध्यायः। श्रीगजानन गणेशः चरण अर्पणमस्तु।